शिक्षणे बालानां रुचीनां प्रवृत्तीनां व्यक्तिगतविभिन्नता विषये विशेषध्यानं दातव्यं। यदा वयं पाठयामः तस्मिन् समये अस्माकं ध्यानं कुत्र भवेत् नाम छात्राणां रुचिः कुत्र अस्ति। छात्राणां रुचिः प्रारम्भिकसमये द्रष्टव्यमेव, छात्राणां रुचिः कुत्र अस्ति, ते कस्मिन् क्षेत्रे नाम प्रवृत्तः भवितुम् इच्छन्ति। पुनश्च कक्षायामपि विभिन्न वर्गस्य छात्राः अपि भवन्ति। अतः एवं प्रकारेण कक्षायाम् अस्माकं भिन्नछात्राः भवन्ति। यतोहि सर्वेषामपि यथा वदामः चॉइस् इति वदामः खलु, सर्वेषां चॉइस् अपि समानं न भवति। सर्वेषां भिन्नं चॉइस् भवति, रुचिः भवति एव सर्वेषां। यथा समाजे अपि पश्यामः, कश्चन अत्यधिकं कटु खादितुम् इच्छति तु कश्चन अत्यधिकं मधुरं खादितुम् इच्छति। कदाचित् कश्चन अत्यधिकं आपलयः अपि खादितुम् इच्छति, कश्चन किमपि नाम न खादितुम् इच्छति, स केवलं पातुम् इच्छति। अतः सर्वेषाम् अपि किं यथा समाजे नाम भिन्नता अस्ति, तथैव शिक्षादानक्षेत्रे अपि बालानां भिन्नरूपेण रुचिः अपि भवति। कश्चन गणितं पठितुम् अत्यधिकम् इच्छति, तर्हि कश्चन विज्ञानम् इतिहासं पठितुं कश्चन इच्छति। अतः शिक्षादानक्षेत्रे अपि बालानां भिन्नरुचिः अस्ति, प्रवृत्तिः अपि तथैव भिन्नं भवति। पुनश्च व्यक्तिगतरूपेण अपि ते भिन्नाः भवन्ति। कश्चन व्यक्तिगतरूपेण कश्चन किञ्चित् पृथुलः भवति, कश्चन क्रूरः भवति, कश्चन अत्यधिकदुष्टः भवति, कश्चन अत्यधिकशान्तशिष्टः छात्रः भवति। अतः एतेषु विषयेषु अस्माकं सर्वदा ध्यानं दातव्यं। नाम शिक्षणसमये बालानां नाम कुत्र द्रष्टव्यं नाम विभिन्नछात्राः भवन्ति खलु, रुचिसम्बन्ध्य भिन्नरुचिसम्बन्धीय छात्राः सन्ति, तेषां चिन्तनं भिन्नं भवति। एकस्यां कक्षायां यदि पश्यामः चेत् यदि 40 छात्राः सन्ति चेत् 40 प्रकाराः छात्राः सन्ति इति। अत्रापि यदि 20 जनाः पश्यन्ति चेत् अत्रापि भिन्न 20 जनाः सन्ति एव। शिक्षादानप्रणालीं सुसम्यक् कर्तुं केचन सिद्धान्ताः सन्ति। अतः अस्माकं शिक्षादानं सम्यक् कर्तुं, सफलताम् आनेतुं, तत्र सफलता यथा वयं प्राप्स्यामः तदर्थं केचन सिद्धान्ताः किं नाम सन्ति एव। सिद्धान्तः इत्युक्ते नियमः इति वक्तुमपि पारयामः एव। नाम ज्येष्ठजनानां यद् वाक्यम् अस्ति तदेव सिद्धान्तमपि वक्तुमपि पारयामः एव। अतः केचन सिद्धान्ताः निर्दिष्टाः सन्ति। एतानि सूत्राणि छात्राणां शिक्षास्तरं वर्धयति। पुनश्च एतानि किं कुर्वन्ति, एतानि सूत्राणि छात्राणां यत् शिक्षास्तरम् अस्ति तत् शिक्षास्तरमेव वर्धयति। यत्र यत्र छात्राणां समस्या भवति तासां समस्यानाम् एव समाधानम् अत्र भवति। अतः छात्राणां समस्यानां समाधानं करोति, पुनश्च तेषां शिक्षायाः स्तरमपि वर्धयति। यथा कश्चन छात्रः अस्ति, सः गणिते अत्यधिकं पठितुम् इच्छति। उदाहरणरूपेण वदामि, अहं नाम यत्र पाठयामि तत्र एकः छात्रः अस्ति, सः अत्यधिकं गणितं पठितुम् इच्छति। तदर्थमपि सः कदाचित् संस्कृतस्य कार्यं कृत्वा गृहकार्यं कृत्वा न आगच्छति। अतः तस्य विकासः कथं भविष्यति तदपि अहं चिन्तयामि। कथं तस्य संस्कृते रुचिः समागमिष्यति, संस्कृतं सः कथम् अधिकाधिकं पठिष्यति, तदर्थम् अहं पश्यामि। अतः एतत् सर्वं किं भवति, सिद्धान्तः भवति एव। इदानीं के च ते एकवारं पश्यामः। प्रारम्भिकसमये सिद्धान्ताः तु बहवः सन्ति एव, तेषु केचन प्रमुखरूपेण सन्ति, तान् एव वयं अत्र चर्चां कुर्मः। प्रारम्भिकसमये अस्ति नियोजनस्य सिद्धान्तः। नाम एकस्मिन् कार्ये छात्रस्य नियोजनम् अस्ति, तदेव अस्ति नियोजनस्य सिद्धान्तः। कार्यशीलतायाः सिद्धान्तः, छात्रः यथा कार्येषु व्यग्रः भविष्यन्ति, व्यस्तः भविष्यन्ति, तदर्थं यः सिद्धान्तः अस्ति। रुचेः सिद्धान्तः, छात्राणां रुचिं दृष्ट्वा रुचेः सिद्धान्तः अपि अस्ति। अभिप्रेरणाया अथवा पुनर्वलनस्य सिद्धान्तः, व्यक्तिगतपरिवर्तनस्य सिद्धान्तः, जीवनयोजनस्य सिद्धान्तः, आवृतेः सिद्धान्तः। एवं प्रकारेण 7 सिद्धान्ताः सन्ति। भवन्तः अवगच्छन्ति यत् साक्षात् प्रश्नः कदापि कुत्रापि न भवति यत् एतेषु कः सिद्धान्तः भाषाशिक्षणसम्पर्के नास्ति इति न पृच्छति। सिचुवेशन् प्रश्नः एव पृच्छति। कश्चन छात्रः गणितं पठितुं न इच्छति, किन्तु सः कक्षायाम् अत्यधिकसंस्कृतसुभाषितानि गानं करोति। एतत् कस्य सिद्धान्तः वर्तते, नाम एतद् भवति रुचेः सिद्धान्तः भवति। अतः विषयं यदि भवन्तः सम्यक् रूपेण अवगच्छन्ति चेत् अत्र नाम भवतः अग्रे नाम कुत्रापि संशयः न भविष्यति। भवन्तः सानन्दम् एतद् विषयं लेखितुमपि पारयन्ति एव। पश्यामः एव प्रारम्भिकसमये प्रत्येकसिद्धान्तसम्पर्के एव। पुनश्च शिक्षणलक्ष्यम् अस्माकं किम् अस्ति एतदपि एकवारं पश्यन्तु। अस्माकं शिक्षादानस्य लक्ष्यं किम् अस्ति, ज्ञानात् अज्ञानं प्रति। इत्युक्ते ज्ञानात् इत्युक्ते ज्ञानम् इत्युक्ते किं, यथा नाम उदाहरणं स्थापयामः। उदाहरणतः नाम विषयप्रवेशः भवति।
प्रत्येकक्षेत्रे ज्ञानम् इत्युक्ते यत्र उदाहरणं भवति, यत्र अस्माकं चेतनावस्था भवति, एतेभ्यः स्थानेभ्यः एव साक्षात् पुस्तके प्रवेशः। यथा ज्ञानात् अज्ञानं प्रति इत्युक्ते पश्यतु, ज्ञानम् इत्युक्ते किम्, अहम् उदाहरणमेकं स्थापयामि। नाम वन्य पशुपक्षीणां सम्पर्के अहं स्थापयामि उदाहरणं। यथा अन्यमेकम् उदाहरणं वदामि। कक्षायां सामान्यज्ञानं जीके पाठनसमये ओडिशायाः नदीनां सम्पर्के पाठनीयमस्ति। अतः अहं किं कृतवान्, प्रारम्भिकसमये एतत्तु ओडिशायाः नदीनां विषये तेषां ज्ञानं नास्ति, अज्ञानिनः ते वर्तन्ते। अतः कथं वक्तव्यम्, अतः प्रारम्भिकसमये अहं प्रारम्भं कृतवान्। संसारे जीवितुं किं किम् आवश्यकं, तदा छात्राः वदन्ति आं संसारे जीवितुं जलम् अन्नं पुनश्च वासगृहे ते आवश्यकानि सन्ति। परवर्ती समये पुनश्च प्रश्नं करोमि, अच्छा जलं विना वयं जीवितुं शक्नुमः वा? छात्राः वदन्ति न, जीवितुं न शक्नुमः। जलं कुत्र कुत्र लभ्यते? छात्राः वदन्ति कूपे, पुनश्च पुष्करण्यां, सरोवरे, समुद्रे, तेषु स्थानेषु लभ्यते। अस्तु, सम्प्रति वयं नदीनां सम्पर्के चर्चां कुर्मः एव, उत्कलस्य नदीनां सम्पर्के चर्चां कुर्मः। नाम एतत् किम् अस्ति, जीवनस्य कृते किं किम् आवश्यकं, पुनश्च जलं कुत्र कुत्र लभ्यते, एतत् सर्वं ज्ञानयुक्तं भवति। अज्ञानं किम् अस्ति, ते न जानन्ति। महानदी इत्युक्ते किं, ब्राह्मणी नदी इत्युक्ते किं, पुनश्च वैतरणी, बुढाबलङ्गी इत्यादि विषये न जानन्ति। अतः एतद् भवति अज्ञानमेव। अतः ज्ञानात् अज्ञानं प्रति एव भवति अस्माकं शिक्षणलक्ष्यं। चेतनात् अचेतनां प्रति, चेतनात् इत्युक्ते ते यद् जानन्ति तदेव अस्ति ज्ञानं, यथा चेतनापि तथैव। चेतनात् अचेतनां प्रति, सरला जटिलं प्रति। सरलम् इत्युक्ते किं भवति, नाम प्रत्यक्ष वस्तु एव सरलं भवति। जटिलं किम् अस्ति, तेषां कृते नियमः जटिलं भवति। अतः सरला जटिलं प्रति एतदपि अस्माकं नियमः अस्ति। पूर्णात् अंशं प्रति, पूर्णरूपेण अथ इत्युक्ते पश्यन्तु, पूर्णरूपेण किम् अस्ति, इदानीं शरीरस्य अङ्गानां विषये पाठयामि। शरीरस्य अङ्गानां विषये पाठनसमये अहं किं करोमि, साक्षात् हस्तं प्रदर्शयामि। एतत् हस्तः इति, हस्तः सम्पूर्णपूर्णः अस्ति एव। इदानीं भवन्तः अवगच्छन्ति इति चिन्तयामि। हस्त इत्युक्ते किम् अस्ति, सम्पूर्णपूर्णमेव हस्तः वर्तते एव। हस्तात् इदानीम् अहम् एकमेकं हस्तस्य पूर्णः अभवत्, इदानीम् अंशं प्रदर्शयामि। अङ्गुलिः, मध्यमा, कनिष्ठा, एकमेकम् अङ्गुलिं प्रदर्शयामि। नखः, अनन्तरं सम्पूर्णरूपेण इदानीं दर्शयामि जानुबन्धः इति। क्षम्यताम्, अंश इत्युक्ते तत्र किं प्रदर्शयामि, मणिबन्धः इति। इदानीं हस्तः पूर्णः आसीत्, अंशः किम् अभवत् एव, मणिबन्धः इति। अतः पूर्णात् अंशं प्रति यद् गच्छति तदपि वर्तते शिक्षणम् अस्माकं लक्ष्यम्। अवगतवन्तः इति चिन्तयामि। नाम पूर्णः अस्ति हस्तः, अंशः अस्ति मणिबन्धः इति। अतः पूर्णात् अंशं प्रति अपि अस्माकं लक्ष्यं भवति एव। निर्दिष्टात् सामान्यं प्रति, निर्दिष्टम् इत्युक्ते किम् अस्ति, निर्दिष्ट इत्युक्ते भवति अत्र उदाहरणानि। सामान्यं किं भवति एव, पुस्तकीयविषयः अस्ति, नियमः। निर्दिष्टरूपेण यथा छात्राणां ज्ञानम् अस्ति तदेव अस्माकं किम् अस्ति, निर्दिष्टरूपेण ते जानन्ति एव। हस्तविषये भवतु अथवा अन्यस्मिन् विषये अपि, पशूनां विषये अपि भवतु, एतेषु विषयेषु ते जानन्ति एव। निर्दिष्टात् सामान्यं प्रति यद् नयति तदेव अस्माकं शिक्षणलक्ष्यं भवति। विश्लेषणात् संश्लेषणात् प्रति, प्रत्यक्षात् अप्रत्यक्षं प्रति। प्रत्यक्षम् इत्युक्ते इदानीं पश्यन्तु, वन्य पशूनां विषये अहं पाठयामि। वन्यपशूनां विषये पाठनात् पूर्वम् अहं किं करोमि, प्रारम्भिकसमये नाम कांश्चन पशूनामेव, केषाञ्चित् पशूनामेव अहं चित्रं प्रदर्शयामि। एतद् धेनुः, एतद् शशकः, एते पशवः कुत्र निवसन्ति? छात्राः वदन्ति पशवः तु वने निवसन्ति। अच्छा, सुन्दरवन इति मम विषयः अस्ति। अधिकाधिकव्याघ्राः कुत्र कस्मिन् वने सन्ति? नाम छात्राः अनन्तरं वदन्ति छात्राः व्याघ्राः उत्कलस्य सिमिलिपाल अभयारण्ये सन्ति। तथैव अन्य कुत्र कुत्र एव व्याघ्राः सन्ति, एतस्मिन् विषये अद्य वयं चर्चां कुर्मः। इत्युक्ते व्याघ्राणां विषये, सिंहस्य विषये सामान्यरूपेण एतत् चित्रं प्रदर्शयामि, यत् पाठयामः तत् प्रत्यक्षं भवति। अप्रत्यक्षं किम् अस्ति, अहं तां नेतुं न शक्नोमि एव। सिमिलिपाल अभयारण्यं प्रति अहं तां नेतुं न शक्नोमि, अहं तां चन्दक अभयारण्यं नेतुं न शक्नोमि। अतः एतत् सर्वं किम् अस्ति, अप्रत्यक्षम् अस्ति। प्रत्यक्षात् अप्रत्यक्षं प्रति एव नेतव्यमेव भवति। एतदपि भवति शिक्षणलक्ष्यम्। एकवारं पुनश्च एव स्मारयामि सर्वेषां विषये एव किं शिक्षणलक्ष्यमस्ति, नाम ज्ञानात् अज्ञानं प्रति इत्युक्ते यत् छात्राः जानन्ति ततः अज्ञानं प्रति नेतव्यं। चेतनात् अचेतनां प्रति, सरलात् जटिलं प्रति, पूर्णात् अंशं प्रति, निर्दिष्टात् सामान्यं प्रति, विश्लेषणात् संश्लेषणं प्रति, प्रत्यक्षात् अप्रत्यक्षं प्रति। इदानीं प्रत्येकसिद्धान्तसम्पर्के सामान्यरूपेण चर्चां कुर्मः। येषां सिद्धान्तानां विषये पूर्वम् अहम् उल्लिखितवान्।
प्रारम्भिकसमये अस्ति नियोजनस्य सिद्धान्तः। नियोजनस्य सिद्धान्तः इत्युक्ते किं? कक्षां प्रति शिक्षादानार्थं गमनात् पूर्वं पाठ्ययोजना भवति। यत्र पाठ्ययोजना शिक्षणसहायकसामग्र्यः उपकरणानि भवन्ति, सामान्यतया पाठनेन सह शिक्षकस्य योजनं भवति। इत्युक्ते पश्यामः वयं प्रायतः बहुषु स्थानेषु पश्यामः शिक्षकाः अथवा वयमपि यदा कदापि लेसन् प्लान् निर्मीय गच्छामः कक्षां प्रति, तदस्माकं किम् अस्ति? योजनम् अभवत् एव। अस्माकं योजनं शिक्षादानेन सह सम्पर्कितः अभवत्। इदानीं कक्षां प्रति शिक्षादानार्थं गमनात् पूर्वम् इदानीं भवन्तः पाठनाय गच्छन्ति, ततः पूर्वं वयं किं कुर्मः? पूर्वयोजनां कुर्मः। अद्य वयं नाम कुतः कियत् पर्यन्तं पाठयामः, कस्मिन् कक्षायां के विषयाः भविष्यन्ति, एतेषु विषयेषु चर्चां कुर्मः, चिन्तनं कुर्मः। गमनात् पूर्वं पाठ्ययोजना भवति। तत्र यत्र पाठ्ययोजना शिक्षणसहायकसामग्र्यः पुनश्च के सन्ति नाम शिक्षणसहायकसामग्र्यः ये सन्ति तानपि वयं सङ्ग्रहं कुर्मः। अद्य मम कोणार्कविषये पाठनीयम् अस्ति, अतः कोणार्कस्य काञ्चन चित्राणि अहं सङ्ग्रहं करोमि। एतदभवत् मम किं नाम शिक्षणेन सह योजनम् अभवत् एव। शिक्षणसहायकसामग्री पुनश्च उपकरणानि इत्युक्ते सहायकोपकरणानि इत्युक्ते पुस्तकानि, लेखनी, मार्जनी एतद् भवन्ति सहायकोपकरणानि। उपकरणानि इत्युक्ते के आगच्छन्ति अत्र? यथा चित्रं भवतु, पीपीटी भवतु, एतत् सर्वम् उपकरणेषु आगच्छन्ति। उपकरणानि भवन्ति। सामान्यतया पाठनेन सह शिक्षकस्य योजनं भवति। इत्युक्ते पाठनात् पूर्वं शिक्षकः यदि किञ्चित् पूर्वसिद्धतां करोति तदेव वक्तुं शक्नुमः योजनस्य सिद्धान्तः इति। इत्युक्ते पाठनात् पूर्वं यत् कार्यं प्रचलति तदेव भवति अस्माकं योजनस्य सिद्धान्तः एव। एकवारं पुनश्च स्पष्टतां करोमि। कक्षां प्रति पाठदानाय गमनात् पूर्वं शिक्षकः यत् व्यवस्थां करोति तदेव उच्यते नियोजनस्य सिद्धान्तः इति। परवर्ती प्रश्नं पश्यन्तु। द्वितीयप्रश्नः क्षम्यतां, परवर्ती विषयः अस्ति एव कार्यशीलता अथवा क्रियाशीलतायाः सिद्धान्तः। सिद्धान्तानां सम्पर्के चर्चां कुर्मः खलु। कार्यशीलता अथवा क्रियाशीलतायाः सिद्धान्तः। सामान्यतः छात्राः कार्यशीलता भवन्ति। ते कृत्वा कर्तुम् इच्छन्ति। सर्वे शिक्षाशास्त्रिणां मतम् इदं। भाषाकक्षासमये सर्वादौ प्रश्नोत्तरी साहित्यिककार्यक्रमे गीतप्रहेलिकाद्वारा कक्षां चालनीयम्। अनेन छात्राः सक्रियता प्रदर्शयन्ति। कार्यशीलता इत्युक्ते किम् अवगच्छन्ति एव। सर्वे कार्यं कृत्वा एव नाम इच्छन्ति। यथा पश्यन्तु, कक्षायामपि कश्चन छात्रः यदि सैलेण्ट् रूपेण अस्ति चेत् सः किमपि करोति। यदि कश्चन कक्षायां यदि छात्रः भवतः कक्षायां यदि सम्यक्तया न शृणोति चेत् सः अपि किमपि खलु करोति एव, कार्यं करोति एव। कश्चन अन्यैः साकं वार्तालापं करोति, कश्चन अन्य कमपि विषयं लिखति। नाम सर्वे इच्छन्ति किमपि कार्यं कर्तुम् इच्छन्ति एव। अतः सामान्यतया वयं किं पश्यामः? छात्राः कार्यशीलता भवन्ति एव। अतः ते कृत्वा ज्ञातुम् इच्छन्ति। पुनश्च एतदपि सर्वेषां शिक्षाशास्त्रिणामपि मतं वर्तते। अतः यदा कदापि वयं कक्षां प्रति गच्छामः तस्मिन् समये अस्माकं किं भवेत्? प्रारम्भिकसमये प्रस्तावना भवेत्। इत्युक्ते प्रारम्भिकसमये प्रश्नोत्तरः भवेत्। यदि नूतनः विषयः अस्ति चेत् तत्र प्रस्तावना नाम समुचितः एव। अन्यथा यदि समानविषयः अस्ति, विगतदिने पाठितवान्, अद्य पुनश्च तदेव रिपीट् करणीयम् अस्ति चेत् तस्मिन् स्थाने केवलम् अस्माकं किं करणीयं नाम पूर्वपाठितविषयाणां किञ्चित् एव अभ्यासं करणीयम् अस्ति एव। अन्यथा साहित्यिककार्यक्रमाणामपि आयोजनं कर्तुं शक्नुमः एव। यथा अहम् इदानीं कारयामि, मम कक्षां प्रति आगमनात् पूर्वम् अथवा आगमनात् परमपि कश्चन एकः नाम शिशुः विद्यार्थी अग्रे समागत्य कश्चन एकं सुभाषितं, कश्चन एकं शब्दम्, अन्य कश्चन एकं धातुरूपम् अग्रे वदिष्यति एव। अनेन सर्वेषां किं भवति? सक्रियता तत्र आगच्छति एव। अतः एतदपि भवति अस्माकं साहित्यिककार्यक्रमः वक्तुं शक्नुमः। अन्यथा इतोपि यदि नाम कार्यक्रमाणाम् आयोजनं कर्तुं शक्नुमः तेनापि लाभः। संस्कृतगीतप्रतियोगिता भवतु, संस्कृतप्रहेलिकाप्रतियोगिता भवतु, संस्कृतभाषणस्पर्धा प्रतियोगिता भवतु, एतदपि भवितुम् अर्हति एव। अतः अनेन अपि नाम छात्राणां ज्ञानवर्धनं भवति एव। अतः एतादृशी व्यवस्था वयं यदि कक्षासु कुर्मः चेत् छात्राः सर्वदा क्रियाशीलतां भवन्ति। ते अपि नाम अत्र सक्रियतया भागं ग्रहीतुम् इच्छन्ति। यदि एवं प्रकारेण कार्यक्रमाणाम् आयोजनं कुर्मः, अग्रिम अनुक्रमाङ्कः यः भवति सः चिन्तयति, अरे मम अनुक्रमाङ्कः कदा आगच्छति, मम अपि तत्र दायित्वं भविष्यति। एवमपि तस्य चिन्तनं भवति एव। सक्रियं सर्वे तत्र भवन्ति एव। परवर्ती प्रश्नः अस्ति रुचेः सिद्धान्तः। छात्राः कदाचित् भाषाकक्षायां पठितुं न इच्छन्ति। अतः रुचि उत्पादनार्थं शिक्षके उपकरणानि, चित्राणि, सङ्गीतस्पर्धा क्रियते, येन छात्राणां पठने रुचिः भवेत्।
उदाहरणरूपेण अत्र एकम् उदाहरणम् अहं स्थापयामि। दिनद्वयात् पूर्वमेव अहं दृष्टवान्, मम कक्षायां कश्चन छात्रः अस्ति, सः संस्कृतविषयस्य अपेक्षया सः गणितं पठितुम् अधिकम् इच्छति एव। अहं दृष्टवान् अपि, अवलोकनम् एकवारद्वयमपि कृतवान्। संस्कृतकक्षायां गणितपुस्तकम् उद्घाट्य उपविशति, अधोभागे उपविश्य किमपि स्थापयति, गृहकार्यं न करोति, तस्य उत्तरं वदति, सः गणिते एव अधिकाधिका रुचिं प्रदर्शयति। एवम् अतः तस्य रुचिः अस्ति गणिते, गणितशिक्षकः तस्मै तथैव पाठयति, यतः तत्र तस्य रुचिः गच्छति। किन्तु किं करणीयं मम, येन तस्य रुचिः समागमिष्यति? अतः तम् एकवारं महत्त्वं बोधितवान्। संस्कृतस्य समानम् एव अस्ति यथा गणितम् अस्ति। पुनश्च संस्कृतस्यापि महत्त्वमपि बोधितवान्, येन सः संस्कृतं पठितुमपि इच्छां प्रदर्शितवान्। छात्रः एवमपि भवति एव, न केवलम् एतदेव अस्ति, अन्यत्रापि तथैव छात्राः सन्ति। संस्कृतं पठितुं कदाचित् ते न इच्छन्ति एव भाषाकक्ष्यां, यतोहि अत्र पद्यानि सन्ति, अत्र गद्यानि सन्ति, अतः एतत् पठितुं ते न इच्छन्ति। अतः तत्र सर्वदा अस्माकं ध्यानं भवेत्, छात्राणां तत्र किञ्चित् रुचि उत्पादनं करणीयमेव। छात्राः कथं पठिष्यन्ति तदर्थम् अस्माकं तेषां विषये किञ्चित् रुचि उत्पादनं करणीयम्। अतः कदाचित् वयम् उपकरणानि नेतुं शक्नुमः। इदानीम् अहं यत्रापि गच्छामि कक्षां पाठनाय, तत्र प्रोजेक्टर् आन् कृत्वा एव पाठयामि, येन छात्राणां रुचिः स्वयमेव आगच्छति एव। यत्र नाम प्रोजेक्टर् नेतुं न शक्नोमि, यत्र प्रोजेक्टर् इत्यस्य व्यवस्था नास्ति, तत्र चित्राणां प्रयोगं करोमि, येन छात्राः नाम पठितुम् इतोपि इच्छन्ति। सङ्गीतस्पर्धा अपि आयोजयितुं वयं शक्नुमः एव कक्षासु एव। पुनश्च अनेन किं भवति, सङ्गीतस्पर्धा इत्यादि द्वारा किं भवति, छात्राणां पठने रुचिः आगच्छति। अतः एतादृशानां व्यवस्थां वयं कर्तुमपि शक्नुमः एव। परवर्ती अभिप्रेरणा अथवा पुनर्वलनस्य सिद्धान्तः। यस्मिन् कौशले छात्रः दुर्बलः भवति, तस्मिन् कौशले छात्राणां विकासार्थं शिक्षकः सततं प्रयासरतः भवेत्। मध्ये मध्ये छात्रेभ्यः अभिप्रेरणा अपि दातव्या। उदाहरणेन सहितमेव अत्र नाम विषयं बोधयामि। यथा उदाहरणरूपेण वयमपि पश्यामः, बहुषु स्थानेषु छात्राः कदाचित् तथा न कुर्वन्ति, कदाचित् तेषां कृते अन्यविषये यथा ते रुचिं प्रदर्शयन्ति, संस्कृते तथा न रुचिं प्रदर्शयन्ति। कदाचित् तेषां कृते तस्य महत्त्वं दातव्यम्। अतः सर्वदा अपि तथैव करणीयं, महत्त्वं सर्वदा संस्कृतस्य बोधयामः चेदपि कदाचित् ते संस्कृतस्य महत्त्वमपि न अवगच्छन्ति। अतः नाम समये समये अपि तेषां कृते अपि अभिप्रेरणा अपि दातव्या। नाम तेषां कृते किञ्चित् वक्तव्यमेव, भवान् यदि संस्कृतं पठति चेत् भवतः नैतिकविकासं भवति। एवं प्रकारेण नाम केचन महापुरुषाणाम् अपि उदाहरणानि अपि प्रदातुमपि शक्नुमः एव। अतः अभिप्रेरणा किञ्चिदपि तेषां कृते अपि दातव्यम्। अभिप्रेरणा भिन्नं भिन्नम् अस्ति एव, बाह्य अभिप्रेरणा अस्ति, आन्तरिक अभिप्रेरणा अस्ति। कदाचित् तेषां कृते लघु कार्यक्रमस्य आयोजनं कृत्वा तत्रापि नाम पुरस्काररूपेण कलमानि अपि प्रदातुमपि शक्नुमः। अतः एवं प्रकारेण अपि नाम विविधा व्यवस्था अपि कर्तुमपि शक्नुमः एव। अतः अभिप्रेरणा अथवा पुनर्वलनस्य किञ्चित् छात्राः यथा अधिकं कार्यं करिष्यन् तदर्थमपि अस्माकं प्रयासः करणीयः अस्ति एव। नाम छात्राः दुर्बलाः सन्ति, छात्राः संस्कृताय प्रयासं करोति, किन्तु नाम तस्य बोधनं न भवति। अतः तस्मिन् स्थाने वयं किञ्चित् अभिप्रेरणा प्रदातुं शक्नुमः एव तेषां कृते। भवान् किञ्चित् नाम अहमपि दृष्टवान्, मम कक्षायां कश्चन छात्रः आसीत्, सः किञ्चित् पुस्तके पठने तथा न आसीत्। अतः अहं तस्य कृते गत्वा उक्तवान् एव, एकवारं सः पठितवान्, किञ्चित् सम्यक् आसीत्, इतोपि एकवारं पठितवान्। अनन्तरं गत्वा उक्तवान्, अरे भवान् तु बहु सम्यक् पठति, इतोपि किञ्चित् पठतु, अभ्यासं करोतु, गृहे गत्वा न्यूनातिन्यूनम् अर्धहोरा पठतु इति। अनन्तरम् इदानीं सः सम्यक् रूपेण पठति। अतः किञ्चित् एवं प्रकारेण अभिप्रेरणा पुनश्च पुनर्वलनमपि छात्राणां कृते वयं प्रदातुं शक्नुमः एव, येन तेषामेव मानसिक अभिवृद्धिः भवति, ते अग्रे अपि अधिकं पठितुमपि इच्छन्ति एव। व्यक्तिगतपरिवर्तनस्य सिद्धान्तः। व्यक्तिगत इत्युक्ते अवगच्छन्ति एव, कक्षायां यदि 42 छात्राः सन्ति चेत् 42 प्रकारकाः छात्राः सन्ति। कक्षायां विविधाः छात्राः वर्तन्ते, केचन पठने दुर्बलाः भवन्ति, केचन लिखने, केचन शुद्ध उच्चारणे असमर्थाः भवन्ति। तो शिक्षकस्य ध्यानं प्रतिछात्रेषु भवेत् एव। शिक्षकः व्यक्तिगतध्यानद्वारा एव छात्राणां समस्या दूरी भवति। अवगतवन्तः इति चिन्तयामि। नाम बहवः छात्राः भवन्ति, विविधप्रकारकाः छात्राः वर्तन्ते एव। केचन दुर्बलाः भवन्ति, केचन सक्रियाः भवन्ति, केचन लेखने समर्थाः न भवन्ति, पुनश्च केचन शुद्ध उच्चारणे समस्या अपि केचन छात्राणां भवति। अतः शिक्षकस्य एतत् दायित्वं भवति, सः प्रत्येकेषु छात्रेषु व्यक्तिगतरूपेण ध्यानं दातव्यमेव। येन तस्य किं भवति, व्यक्ति नाम सम्पूर्णकक्षायाः विकासः भवति।
भिन्न भिन्न कक्षां प्रति प्रवेशं कुर्मः चेत् कश्चन संस्कृतं पठितुं न शक्नोति, कश्चन संस्कृतेन लेखितुं न शक्नोति। अतः विविधाः छात्राः सन्ति, केषां रुचिः न भवति। अतः शिक्षकस्य दायित्वं भवति, यः पठितुं न सम्भवति तदर्थम् अस्माकं किं करणीयं, यः लेखितुं न शक्नोति तस्य कृते किं करणीयम्, एतावत् व्यक्तिगतध्यानं दातव्यम्। अतः शिक्षकः एतेषु विषयेषु अपि किञ्चित् ध्यानं दातव्यम्। एकः भाषाशिक्षकरूपेण एतत् महत्त्वपूर्णदायित्वं भवति एव। प्रश्नपि एव एतादृशाः अपि भवन्ति, शिक्षकस्य ध्यानं कुत्र भवेत्, अथवा प्रश्नपत्र केषां समादृत्य भवेत्, मन्दबुद्धिछात्राणां समादृत्य अथवा उत्तमछात्रान् दृष्ट्वा दुर्बलछात्रान् दृष्ट्वा, एवं प्रकारेण भिन्नभिन्नप्रश्नाः भवन्ति एव। अतः एतत् किमस्ति, व्यक्तिगतपरिवर्तनस्य सिद्धान्तः अस्ति। कक्षायां विविधाः छात्राः सन्ति, कस्यचित् पठने रुचिः भवति, कस्यचित् लेखने रुचिः न भवति, कस्यचित् शुद्ध उच्चारणे समस्या अस्ति। अतः शिक्षकरूपेण तस्य मुख्यं दायित्वं भवति सर्वेषां छात्राणां प्रति एव दृष्टिः स्वस्य निक्षेपं करणीयम्। अनेन किं भवति, छात्राणाम् उन्नतिः भवितुम् अर्हति। पुनश्च एतद् वर्तते व्यक्तिगतसिद्धान्तः इति। परवर्ती अस्ति जीवनयोजनस्य सिद्धान्तः। शिक्षणं सर्वदा अस्माकं किं भवेत्, जीवनोपयोगी भवेत्। कक्षायां शिक्षकैः सर्वदा छात्राणां जीवनेन सह सम्बन्धित उदाहरणैः एव पाठनीयम्। अस्माकं सर्वदा ध्यानं भवेत् एव, यदा कदापि वयं पाठयामः जीवनस्य साक्षात् ज्वलन्त उदाहरणं यदि प्रदाय पाठयामः चेत् किं भवति, छात्राः किञ्चित् अधिक उत्साहिनः भवन्ति। कदाचित् यथा इदानीन्तनछात्राः सन्ति, कदाचित् ते सेलिब्रिटीनाम् इच्छन्ति एव, यथा कश्चन क्रीडकः अस्ति महापुरुषाणाम् अपेक्षया तेषाम् इच्छन्ति एव। अतः महापुरुषाणां जीवनसन्दर्भात्, कदाचित् विविधक्रीडकानां जीवनसन्दर्भात्, पुनश्च यत् नायकनायिका यदि सन्ति उत्तमनायकनायिकाः तेषां सन्दर्भात् अपि उदाहरणानि प्रदातुम् अपि शक्नुमः। अनेन किं भवति, ते प्रत्यक्ष उदाहरणं प्राप्नुवन्ति, कदाचित् ते नाम तैः महापुरुषैः एव ते परिवर्तिताः भवन्ति। अतः शिक्षणं सर्वदा अस्माकं किं भवेत्, जीवन उपयोगी भवेत्। कक्षायां शिक्षकः यत् किमपि पाठयति सर्वदा तत्र छात्राणां जीवनेन सह सम्बन्धितः भवेत् एव। उदाहरणानि अपि तथैव भवेत्। कदाचित् वयं किमपि विषयं पाठयामः, तस्य उपयोगः तस्य जीवनेन सह अस्ति। अहम् एकस्मिन् स्थाने जीके पाठितवान्, जीके इत्युक्ते जनरल् नालेज् पाठितवान्। विद्यालयछात्राः सन्ति, विद्यालये पाठितवान् जनरल् नालेज्। इदानीं छात्राणां कृते एव बोधनीयं मम प्रारम्भिकसमये आसीत् साधारणविज्ञानस्य मूल्यं स्वजीवनेन सह कुत्र अस्ति इति। अनन्तरं तदेव मम अनन्तरं तत् पाठयामि चेत् छात्राः तस्य महत्त्वम् अवगच्छन्ति। अन्यथा यदि नाम साधारणज्ञानं किम् अस्ति, एतत् परीक्षासु एतस्मात् अपि परीक्षासु प्रश्नः न आगच्छति, अतः अहम् एतस्य नाम ते मूल्यम् एतस्य न अवगच्छन्ति। अतः तत्रापि अस्माकं ध्यानं भवेत् यत् नाम यत् किमपि विषयम् अहं पाठयामि तं सः विषयः एव अस्माकं जीवनेन सह सम्पर्कितः अस्ति। यदि एतद् एव सः अवगच्छति चेत् तेन अपि बहु लाभः भवति एव। तदर्थं किं करणीयं, सर्वदा उदाहरणानि तत्र स्थापनीयानि, साक्षात् उपकरणानि अपि स्थापनीयानि। आवृत्तेः सिद्धान्तः परवर्ती बिन्दुः अस्ति एव। शिक्षामनोवैज्ञानिकानां मतानुसारं भाषाशिक्षणे आवृत्तेः महत्त्वम् अधिकं भवति। यदि छात्राः अधिकाधिक आवृत्तिं कुर्वन्ति ते विषयान् स्मरणं कुर्वन्ति। तदर्थं संस्कृतशिक्षकत्वेन प्रत्यहं सुभाषितानां, प्रहेलिकानां, गीतानाम् आवृत्तिः करणीया एव। नाम प्राचीनकालस्य या शिक्षादानपद्धतिः आसीत् तत्र भवन्तः प्रायः जानन्ति एव, तत्रापि आवृत्तेः महत्त्वम् अधिकम् आसीत्। तत्र मौखिककार्यकलापः अधिकः आसीत्। मनोवैज्ञानिकानाम् अपि तत्र मतमपि एतत् वर्तते, नाम आवृत्तेः महत्त्वं शिक्षादानक्षेत्रे अधिकम् अस्ति एव। यदि छात्रः अधिकाधिकम् आवृत्तिं करोति तस्य किं भवति, प्रथमबिन्दुः अस्ति स्मरणशक्तेः वृद्धिः भवति। तामस्य अधिकं विषयं स्मरणं कर्तुमपि पारयन्ति एव। कदाचित् चिन्तनशक्तिः न्यूनं भवति किन्तु स्मरणशक्तिः तस्य वर्धते एव। तदर्थं संस्कृतशिक्षकत्वेन अस्माकं किं करणीयम्, अस्माकम् आवृत्तिविषयकः अस्ति, नाम अस्माकं तु सूत्राणि न सन्ति। अतः सुभाषितानाम् अभ्यासं कण्ठस्थीकरणाय वक्तुं शक्नुमः, प्रहेलिकानां कण्ठस्थीकर्तुम् अपि वक्तुं शक्नुमः, संस्कृतगीतानाम् अपि वयं तत्र आवृत्तिं कर्तुम् अपि वयं वक्तुं पारयामः एव। अतः एतदेव वर्तते एव संस्कृतशिक्षकत्वेन अस्माकं नाम आवृत्तिक्षेत्रे अपि अस्माकं किञ्चित् ध्यानं भवेत्। पुरातना एव पद्धतिः आसीत्, पुरातनकाले अपि वयम् आवृत्तिनिमित्तम् एव अधिकं बलम् अददात् एव, इदानीमपि तस्य महत्त्वम् अस्ति एव। येन आवृत्तिद्वारा एव किं भवति, नाम छात्राणां विकासः भवति एव, नाम तेषां स्मरणशक्तेः वर्धनं भवति। अतः एकः संस्कृतशिक्षकरूपेण एव एतेषु विषयेषु अपि ध्यानं दातव्यम्। अतः सुभाषितानां ते आवृत्तिं कथं करिष्यन्ति, तदर्थं प्रतियोगितायाः आयोजनं कर्तुं शक्नोति। नाम सप्ताहे यदि कक्षात्रयम् अस्ति संस्कृतस्य, एकस्यां कक्षायां भवन्तः
सुभाषितस्य व्यवस्थां कर्तुं शक्नोति एव। नाम सुभाषितप्रतियोगिता इति अस्ति, भवन्तः पञ्चपञ्चसुभाषितानि अभ्यासं कृत्वा आगच्छन्तु, सम्यक् रूपेण यः वदति तस्य कृते पुरस्कारः अस्ति। प्रहेलिकानामपि व्यवस्थां कर्तुं शक्नुमः। अत्रापि छात्राः रुचिं प्रदर्शयन्ति, प्रहेलिका अधिकः यः वदति तस्य कृते पुरस्कारः। गीतानामपि व्यवस्थां कर्तुं शक्नुमः, अनेनापि छात्राः अभिप्रेरिताः भवन्ति, पुनश्च कार्येषु अपि कार्यमपि कर्तुम् इच्छन्ति अपि। परवर्ती अन्तिमसिद्धान्तः अस्ति एव, एतदेव सप्तसिद्धान्ताः आसन् एव, एतेषां विषये वयं चर्चां कृतवन्तः इति। एतेषां सिद्धान्तानां यदि पालनं कक्षायां यदि शिक्षकः करोति चेत् बहु लाभः छात्राणामेव भवति। नाम एते केवलं मम एतद् लिखितमस्ति इति नास्ति, एतद् बहूनां मनोवैज्ञानिकानामपि मतमपि एतद् वर्तते। नाम यदि वयं शिक्षणसिद्धान्तानां यदि परिपालनं यदि कक्षासु कुर्मः, नाम ये सप्तसिद्धान्ताः मुख्यतः सन्ति, छात्राणां व्यक्तिगतध्यानं भवतु, आवृत्तेः सिद्धान्तः भवतु, रुचेः सिद्धान्तं भवतु, जीवन उपयोगी सिद्धान्तः भवति, यदि एतेषां परिपालनं यदि अस्माकं कक्षासु भवति, छात्राणां किं भवति, बहु लाभः भवति। छात्राः अपि स्वयम् अभिप्रेरिताः भवन्ति, स्वयं पठितुमपि इच्छन्ति। अतः सर्वदा एकः संस्कृतशिक्षकरूपेण एतेषां विषये अस्माकं ध्यानं दातव्यमेव। परीक्षावियोगी ये बिन्दवः आसन् तेषां सम्पर्के सम्प्रति तु कृतवन्तः एव। पुनश्च मिलामः एकस्मिन् नूतनसत्रे, तत्र प्रश्नोत्तराणामपि चर्चां कुर्मः। तावत्पर्यन्तं विरमामि। मित्राणि, जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः। नमस्कार मित्राणि, शुभसन्ध्या। ओडिशा कॉन्ट्रैक्ट हाईस्कूल टीचर विंशति 22